दशकं 58 दावाग्निमोक्षः ऋतुवर्णनं च। त्वयि विहरणलोले बालजालै प्रलम्ब प्रमथनसविलम्बे धेनवस्वैरचाराः तृणकुतुकनिविष्टाः दूरदूरं चरन्त्यः किमपि विपिनमैषी काक्यमीशां बभूवुः। अनधिगतनिदाग क्रौर्यवृन्दावनान्तात् बहिरिदमुपयाताः काननं धेनवस्ताः तव विरहविषण्णाः ऊष्मलग्रीष्मताप प्रसरविसरदम्बस्याकुला स्तम्भमापुः। तदनु सहसहायैः दूरमन्विष्य शौर्ये गलितसरणिमुञ्जारण्यसञ्जातखेदम् पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमारात् त्वयि गतवती हि सर्वतोऽग्निर्जजृम्भे। सकलहरितिदीप्ते घोरबाङ्कारभीमे शिखिनिविगतमार्गाः अर्धदग्धा इवार्ताः। अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम्। अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु। क्वनु दवदहनोऽसौ कुत्र मुञ्जाटवी सा सपदि ववृतिरेते हन्तभाण्डीरदेशे। जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः। पुनरपि विपिनान्ते प्राचरपाटलादि प्रसवनिकरमात्र ग्राह्यकर्मानुभावे। त्वयि विमुखमिवोच्चैः तापभारं वहन्तं तव भजन वदन्त पङ्कमुच्छोषयन्तं। तव भुजवदुदञ्च भूरितेजप्रवाहं तपसमयमनैषीः यामुनेषु स्थलेषु। तदनु जलदजालैः त्वद्वपुस्तुल्यभाभिः विकसदमलविद्युत्पीतवासो विलासैः। सकलभुवनबाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः। कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेका काकुभिस्तोत्रकारी। स्फुटकुटजकदम्बस्तोमपुष्पाञ्जलिं च प्रविदददनुबेजे देवगोवर्धनोऽसौ। अथ शरदमुपेतां ताम्बवद्भक्तचेतो विमलसलिलपुरां मानयन् काननेषु। तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम्। श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।